मुदा करात्तमोदकं सदा विमुक्तिसाधकम् कलाधरापतंसकं पिलासि लोकरक्षकम् अनायकैकनायकं विनाशिते फदैत्यकं न दाशुभाशुनाशकं न मामितं विनायकम् न तेतरादिभिकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम् महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेदरोदरं परं परे भवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्दनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारिणं भजे पुराणवारणम् निदान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अजिन्त्यरूपमन्दहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेकमेव चिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहम् प्रजल्पदि प्रभातके हृदि स्मरन् गणेश्वरम् अरोगदामदोषदां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्